ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే వింశం దశకం వృషభయోగీశ్వరచరితం వర్ణనం. ప్రియవ్రతస్య ప్రియపుత్రభూతాత్ ఆగ్నేధ్రరాజాత్ ఉదితో హి నాభిః త్వాం దృష్టవాన్ ఇష్టదమ్మిష్టిमध्ये తవైవ తుష్ట్యై కృతయజ్ఞకర్మా అభిష్టుతస్తత్ర మునీశ్వరైస్త్వం राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहम् इति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वमंशतोऽभूत् ऋषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यददास्सु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवाभवन् योगिवरानवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिः तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीम् अहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ. ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే వింశం దశకం సమాప్తం.